श्री पद्मावत्यै नमः। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरंगधामेश्वरीं दासीभूत समस्तदेववनितां लोकैकदीपांकुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगंगाधरां त्वां त्रैलोक्यकुटुंबिनीं सरसिजां वंदे मुकुंद प्रियां। श्री मुकुंदन प्रिय भामिनी श्री पद्मावती अम्मनवरु नेलसिरुवंतह दिव्यवादई तिरुचानूरु क्षेत्रदल्ली प्रतिनित्य नेरवेरुवंतह नित्य कल्याणोत्सव पद्मावती श्रीनिवासर दिव्य विवाह महोत्सव इदो प्रारंभवागुत्तिदे। पुण्याह वाचनेयोंदिगे पांचरात्र आगम विधिया अनुसारवागि नडेयुवंतह ई दिव्य कल्याणोत्सवदल्ली इदो प्रारंभ कालदल्ली वासुदेव पुण्याह वाचनवन्नु अर्चकरिल्ली प्रारंभिसुत्तिदारे। श्रद्धा भक्तिगळिंद आ देवी सिद्धिदायिनियादंतह सिद्धिबुद्धि प्रदायिनियादंतह महालक्ष्मियन्नु नावेल्लरू कूड ई संदर्भदल्ली ध्यानिसि प्रार्थिसोण। महालक्ष्मिय विशेषवाद अनुग्रहवन्नु नावेल्लरू कूड पडेयुवरागोण। श्रीनिवासनु समस्त ब्रह्मादि देवतेगळिगू कूड ओडेयनेनिसि ई समस्त सृष्टिगू कूड नायकनागि जगन्नायकनेनिसिरुवाग देवी श्री महालक्ष्मियु समस्त जगत्तिन मातेयागि जगन्माते एनिसुत्तिद्दाळे। इंतह ई लक्ष्मी श्रीनिवासर पद्मावती श्रीनिवासर दिव्य विवाह महोत्सव तिरुचानूरु क्षेत्रदल्लि नडेयुत्तिरुवुदन्नु नोडि ನಾವೆಲ್ಲರೂ ಕೂಡ ಪರಮಾನಂದದಿಂದ ಈ ವಿಶೇಷವಾದ ಉತ್ಸವದ ದರ್ಶನವನ್ನು ಮಾಡಿಕೊಳ್ಳುವವರಾಗೋಣ। ಮಹಾಲಕ್ಷ್ಮಿ ತನ್ನ ದಿವ್ಯವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ಸಮಸ್ತ ಭಕ್ತರ ಮೇಲೆಯೂ ಕೂಡ ಈ ಒಂದು ಕ್ಷೇತ್ರದಲ್ಲಿ ಕುಳಿತು ಎಲ್ಲರ ಮೇಲೆಯೂ ಕೂಡ ವರ್ಷಿಸುತ್ತಿದ್ದಾಳೆ। ಇಂತಹ ಈ ವಿಶೇಷವಾದ ಕ್ಷೇತ್ರದ ಅದ್ಭುತವಾದಂತಹ ಒಂದು ಮಹತ್ವವನ್ನು ಚಿಂತನೆ ಮಾಡುತ್ತಾ ಶ್ರೀನಿವಾಸನು ಪದ್ಮಾವತಿಯನ್ನು ವಿವಾಹವಾದಂತಹ ದಿವ್ಯವಾದ ಆ ವಿವಾಹ ಮಹೋತ್ಸವದ ಸಂದರ್ಭವನ್ನು ಜನಕರಾಜನು ಶತಾನಂದ ಮಹರ್ಷಿಗಳಿಂದ ಕೇಳಿ ತಿಳಿದುಕೊಳ್ಳುತ್ತಾನೆಯಂತೆ। ಹೀಗೆ ಪದ್ಮಾವತಿ ಶ್ರೀನಿವಾಸರ ಕಲ್ಯಾಣ ಕಾಲದಲ್ಲಿ ಶತಾನಂದರನ್ನು ಜನಕರಾಜನು ಕೇಳಿಕೊಳ್ಳುತ್ತಾನೆ ಪದ್ಮಾವತಿ ಶ್ರೀನಿವಾಸರ ಈ ದಿವ್ಯ ವಿವಾಹ ಮಹೋತ್ಸವ ಹೇಗೆ ನಡೆಯಿತು ಎನ್ನುವುದನ್ನು। ಭವಿಷ್ಯೋತ್ತರ ಪುರಾಣದಲ್ಲಿ ಶ್ರೀ ವೆಂಕಟೇಶ ಮಹಾತ್ಮ್ಯದಲ್ಲಿ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಸಮಾಗಮ ಯೋಗದಲ್ಲಿ ವಿಶೇಷವಾಗಿ ಲಕ್ಷ್ಮೀ ಶ್ರೀನಿವಾಸರ ಅಂದರೆ ಪದ್ಮಾವತಿ ಶ್ರೀನಿವಾಸರ ವಿವಾಹದ ವರ್ಣನೆಯನ್ನು ನೀಡಲಾಗಿದೆ। ಅದರಂತೆ ದಿವ್ಯವಾದಂತಹ ಈ ಕಲ್ಯಾಣೋತ್ಸವದ ಅದ್ಭುತವಾದಂತಹ ಮಹಿಮೆಯನ್ನು ನಾವೆಲ್ಲರೂ ದರ್ಶಿಸಿಕೊಂಡು ಬ್ರಾಹ್ಮಣೆ ಪವಿತ್ರೇಣ ಆತ್ಮನೇ ಸದಾ ಸಹಸ್ರಧಾರೇಣ ಪಾವಮಾನ್ಯಪುನಂತು ಮಾ ರಾಜಾಪತ್ಯಂ ಪವಿತ್ರಂ ಸದಾಧ್ಯಾಮಗಂ ಹಿರಣ್ಮಯಂ ತೇನ ಬ್ರಹ್ಮವಿದಾವಯಂ ಭೋಗಂ ಬ್ರಹ್ಮವನೇಮಹೆ ಇಂದ್ರಸ್ಸು ನೀತಿ ಸಹಮಾಪುನಾತು ಸಾಮಸ್ವರುಣ ಸಮೇಜ್ಯಾಜಾಣ ವಿಪ್ರಾತು ಜಾತವೇದ ಮೂರ್ಜಯಂಚ ಪುನಾತು ಭೋರ್ಭವಸ್ವಹಾದಸಂಯೋರಾವೃಣೀಮಹೆ ಗಾತುಂ ಯಜ್ಞಾಯಾಂ ಗಾತುಂ ಯಜ್ಞಪದಯೇ ದೈವೀ ಸ್ವಸ್ತಿರಸ್ತು ನಃ ಸಜ್ಜನ್ಮಾನುಷೇಭ್ಯಃ ಭೋರ್ಧಂ ವಿಜಾತವೇ ರಜಂ ಶನಾಸ್ತದ್ವಿಪದೇಶಂಚರುಷ್ಪದೇ ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿಃ।
ओम प्रजापतरते प्रजापतिहे प्रजायते प्राजाः असृजपासार विजानाः मङ्गतासा यो इन्द्रियम् आत्मन्नयते प्राजाहा खलु वै यजः यजते सहायते भवति आयो ये पातया इन्द्रियं वीर्यं यजमानः आत्मन्न धत्ते हृदिवाग्नेन भवयते मिथुनं सारस्वत्या सौम्येन दधाति प्रेति ब्रह्मा वै देवानास्मै प्रेति स्वादेव्यः वै प्रजाय प्रारा प्रजायते प्रारास्मै प्रेति ेन भोजापलमोन्द्राग्नेन सभायते प्रासभायत्रः निर्वरणात्वाय वारुणाचदायन्द्रायते लभते मज्जदायमाने दधाति पुरस्तात् ऐन्द्रस्यादेवयते लभते एव वै अन्नम् एव पुरस्तात् दत्ते तस्मात् पुरस्तात् अन्नमाचरे ऐन्द्रम् आलभ्य मारुतं यदि लभते वेदे वै मारुतः विदं एवास्मि अन्नदे भद्राते यदि कामयेताया भगतै च सा वेदि रुध्यतामि यः वरुद्धै च वरुद्धः सः वेदि गच्छतो यदि ऐन्द्रस्य लोके वारुणौ यदि लभेत वारुणस्य लोके ऐन्द्रौ यः एव भगतै च भगतः सः वेदि रुध्यते यः वरुद्धै च विवाह दैत्यभिवाहतः अपामारणेद प्रजायते दक्षिणतः विवाह दैत्यपावाहतः अवरुणग्राहाय ृदेवते यजमानो कुशाणं भद्रेषु अपीति सृजते स अस्मै रूपाणि वीति करोति हन्ति वै ततो सोमं यतोऽभिशृण्वन्ति चपि शृण्वन्ति यतो सौम्यः भवति यदा मृता च अनुस्तरणे मिच्छरोऽनुस्तरणे हन्ति धातृ एव ततो यत् उत्तरार्धैश्चोत्तरार्धे भावज आजूयात् देवतार्ज समतमिति समतं दद्यातु दक्षिणार्धैर् अर्धेर्होदेशा वै पितॄणां दिगो स्वायाम् एवादिशि पितृ निरवदयदैतिमे अवदयत् उद्गातृभ्य इत्युद्गातृभ्यारन्ति आदेवज्जैर्दामादेवज्जा वै सौम्यः यतो एवासाम्नः झम्भट् कुर्वन्तीति झम्भट् कुर्वन्ति तस्सा एवासा शान्ति अवेति ईक्षन्ते पवित्रं वै सौम्यः आत्मानम् एवापवजन्ते य आत्मानम् ना परिपश्येति परि पश्येतु इदा सुरतीता सोऽस्यातु अभिदतमिच्छवेदृं कृत्वा वेदीक्षेत
अस्मिन्नो हि आत्मानं परिवसतेति परिवसते धोति आत्मानं एव वयते यः गतमना इति गतमनः जातु सावेति ईक्षेता यतो मे मनः रागतमिति परागतं यतो वा मे अपरागतमित्यपरागतं राज्ञा सोमेन ततो वयम् अस्मासु धारयामसीति मनः एवात्मनो दाधारान गतमनः इति गतमनः भवति अवेति वै तृतीयसमन इति तृतीयासमने यज्ञः रामति जानातनि जानम् अभीति आज्ञा वैष्णव्ये जाज्ञा वैष्णव्यार्जाघृतसायजरेऽग्ने सर्वा देवता विष्णो यज्ञः देवता जायेव यज्ञं जातधार उपाकंश्चिच्युपाकंशो यजति मिथुनत्वा यदि मिथुनात्वा च ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति मित्रः यज्ञस्वाश्रेष्ठमिति सो यज्ञपते अरुणः श्रेष्ठमिति सो यज्ञं क्वा तर्हि यज्ञः क्वा यजमानः भवति इति यतो मैत्रावृणे मिति मैत्रावृणे अजाम् आलभत इच्छालभते मित्रेण एवाहिज्ञसा श्रेष्ठमिति सो इष्टो समयति वरुणेन दुरिष्टमिति सो इष्टो न आर्द्यो यदि अर्चति यजमानः यथा वै आङ्गलेन उर्वरां प्रविन्दन्ते तीव्र भिन्दन्ते हेवां रक्षा मयि चलको सा मे एते भिन्दः यतो मैत्रावृणीमिति मयि वृणीमसाम् यज्ञाय एवा प्रभिन्नाय तीव्रा भिन्नाय अन्ववा सदे जनो वा सदेशां यदयामानिति याता यामानि वै छन्दांसेयायिजानाः छन्दसाम् यतो मैत्रावृणे मिति मैत्रावृणे मदाम् आलभ दैत्यालभते छन्दांसे एवा पुनः येति प्रीणाति यया दयामत्वा ये तया दयामत्वायासो इति छन्दस्विति छन्दासो एवारसं दधाति वैन्द्रियं वीर्यं वेति अभजन्त ततः यद् अत्यधिष्यते तदे अधिष्यता तद् अधिग्राह्या इत्यदि ग्राह्याः अधिग्राह्यानामित्यधिग्राह्यत्वमित्यधिग्राह्यत्वं यद् अधिग्राह्या इत्यदि ग्राह्याः गृह्यन्ते एव तद् वीर्यं यजमानः आग्नेयेन इन्द्रियम् ऐन्द्रेण ब्रह्मवर्चसमिति ब्रह्मवर्चसं शौर्येण उपस्तम्भनमित्युपस्तम्भनं वै एतद् यज्ञस्य यद्ग्राह्या इत्यदि ग्राह्याः चक्रेति पृष्ठानि यद् पृष्ठेन इन्द्रियाद् प्राञ्चौ यज्ञं पृष्ठानि समिति श्रेयो यद् उक्षे यज्ञम् अधिग्राह्या इत्यदि ग्राह्या विश्वाचरे सर्वपृष्ठैः सर्वापृष्ठे ग्रहीतव्याः यज्ञस्य सदनुत्वाय सवीर्यत्वाय आपतरति प्रजापतेः देवेभ्यः यज्ञ यादिशदिति आदिशति सः प्रियाः तनोः अपनीति अधत्ता तद् ग्राह्याः भवन् विधनृतिवेदनो तस्य यज्ञः इति यस्याधिग्राह्या इत्यदि ग्राह्यन्ते इति ग्रहीतव्याः यज्ञस्य सनोत्वाय सनोत्वाय देवताः सर्वाः सदृशैः आसन्नताः न हे देवाः यदेतान् ग्रहान् आग्नेयम् अग्ने ऐन्द्रम् इन्द्रः सौर्यं सूर्यः ततः वैदे अन्नवे देवतावे यावृतमिति मे आवृतम् अगच्छन् विदुषः यते ग्रहाः गृह्यन्ते व्यावृतमिति मे आवृतम् एव गच्छति मे लोकाः वीर्याः कार्याः इति आहो आग्नेयेन अस्मिन्
लोके ज्योति इंद्रेण अंतरिक्षेन्द्रवायो इंद्रवायो लोके ज्योति ज्योतिष्मे लोका सामने सामने ग्रहाने बंबा विश्ववयसा बंबा विश्ववयसौ अवित्ता परांच अर्वांच प्रेति विदुषा ये ग्रहा प्रेति अस्मे परांच अर्वांच भ्रातृव्यसुरादाभ्येना भ्रातृव्यामयि प्रजापते प्रजापते मोक्षरीतदे मोक्षरी मुक्तिमुच्यते सोमंते सोमे अन्यमाने ब्रह्मवादन ब्रह्मवादिनः वदन्ति यजमानः कुरुते जीवन्ने समर्कमितुम् लोकं येति देवग्रहैः वै यदायत् स्वागा लोका प्रेति अभवत देता
प्रजापति प्रजापति मोपेते वज्र वै षोडशे वज्र प्रातस्तवनमिति प्रातस्तवनं स्वात् एव योने निर्दिग्नाति सवने सवनैति सवने सवने सवनात् सवनादिति सवनात् सवनात् एव येन मृदे गणैति तदीय सवनैति तदीय सवने वज्रावै षोडशे बसवा तृतीय सवनमिति तृतीय सवन वज्रेण एव तृतीय सवनादिति तृतीय सवनात् सवनावेति रुन्धेन उच्चे गृह्णीयात् तदेति प्राजा वै बसवः उक्षानि यत् उक्षे गृह्णीयात् प्रजामिति अस्यानिरति दहेत् रात्रै च ते रात्रे गृह्णीयात् वज्रा वै षोडशे वज्रेण एव व्यावृत कामहाज्रृणादिदायन वज्रभूते ओत्रं भवते प्रदेशित्याय इति प्रदेशिते हरिवदिति हरिवदोदसुरेन्द्रस्य प्रियं धाम पद्मावती हृदय रमण गोविंद गोविंद श्री पद्मावती श्रीनिवासर दिव्य विवाह महोत्सव अंगवागी कन्यादान कैंकर्य प्रारंभवागुत्तिदे पद्मावती श्रीनिवासरिब्बर ई विवाह विशेषवन्नु श्रीनिवास कल्याण अंतर्गत चिंतन नारदनु बंदु देवी श्री पद्मावती करवन्नु नोडि अवळिगे श्रीनिवासने वरनागुत्ताने एंदु हेळि होगुत्ताने अंते नंतर मृगया विहारक्कागि बंदंतह श्रीनिवासनु पद्मावती सखियरन्नु पद्मावतियन्नु नोडुत्ताने इदु स्त्रीयरु विहार माडुवंतह स्थळ इल्लि पुरुषरु बरुवंतिल्ल एंदु पद्मावती सखियरेल्लरू कूड कल्लिन मळेयन्ने सुरिसुत्तारे श्रीनिवासन मेले हागे ಆ ಸಮಯದಲ್ಲಿ ಶ್ರೀನಿವಾಸ ಪದ್ಮಾವತಿ ಇಬ್ಬರೂ ಕೂಡ ಒಬ್ಬರನ್ನೊಬ್ಬರು ನೋಡಿಕೊಳ್ಳುತ್ತಾರೆ ಅಂತೆ ಹಾಗೆ ಶ್ರೀನಿವಾಸನನ್ನು ಕಂಡ ನಂತರ ಸಾಕ್ಷಾತ್ ಲಕ್ಷ್ಮೀ ಸ್ವರೂಪಳಾದಂತಹ ಆ ಪದ್ಮಾವತಿ ಶ್ರೀನಿವಾಸನ ದರ್ಶನವನ್ನು ಮಾಡಿಕೊಂಡವಳಾಗಿ ನಂತರ ಹಿಂದಿರುಗಿ ಅವರು ತಮ್ಮ ಅರಮನೆಗೆ ಹೋದ ನಂತರನೂ ಕೂಡ ಶ್ರೀನಿವಾಸನದ್ದೇ ಧ್ಯಾನದಲ್ಲಿ ಆ ಶ್ರೀನಿವಾಸನ ಪ್ರೇಮ ವಿರಹದಲ್ಲಿ ಇದ್ದು ಬಿಡುತ್ತಾಳೆ ಪದ್ಮಾವತಿ
ಅದೇ ರೀತಿ ಶ್ರೀನಿವಾಸನೂ ಕೂಡ ಹಣೆಯಲ್ಲಿ ಗಾಯಗೊಂಡವನಾಗಿ ಪದ್ಮಾವತಿಯ ಒಂದು ಸ್ಮರಣೆಯಲ್ಲಿಯೇನೇ ಬಕುಳ ಮಾಲಿಕೆಯ ಆಶ್ರಮಕ್ಕೆ ಹಿಂದಿರುಗುತ್ತಾನೆ. ನಂತರ ಅಲ್ಲಿಗೆ ಮನೆಗೆ ಹೋಗಿದ್ದ ನಂತರ ಶ್ರೀನಿವಾಸನ ಜ್ವರಪೀಡಿತನಾಗಿರತಕ್ಕಂತಹ ಶ್ರೀನಿವಾಸನನ್ನು ನೋಡಿ ಬಕುಳ ಮಾಲಿಕೆ ಕೇಳುತ್ತಾಳೆ, ಮಗು ನಿನ್ನ ಈ ಒಂದು ನೋವಿಗೆ ಕಾರಣವೇನು ಎಂದು. ಆಗ ಶ್ರೀನಿವಾಸ ಹೇಳುತ್ತಾನೆ, ಅಮ್ಮ ನಾನು ಅಲ್ಲಿ ಒಂದು ಕನ್ಯೆಯನ್ನು ನೋಡಿದ್ದೇನೆ ಉದ್ಯಾನವನದಲ್ಲಿ, ನನಗೆ ಅವಳನ್ನು ವಿವಾಹವಾಗಬೇಕು ಎಂದು ಮನಸ್ಸಾಗಿದೆ. ಹಾಗಾಗಿ ದಯವಿಟ್ಟು ನೀನು ಆಕಾಶರಾಜನಲ್ಲಿಗೆ ಹೋಗಿ ಪದ್ಮಾವತಿಯನ್ನು ನನಗೆ ಕೊಟ್ಟು ಮದುವೆ ಮಾಡಿಸುವಂತೆ ಮಾತು ತಗೊಂಡು ಬಾ ಎಂದು ಬಕುಳ ಮಾಲಿಕೆಯನ್ನು ಕೇಳಿಕೊಳ್ಳುತ್ತಾನೆ. ಹೀಗೆ ಶ್ರೀನಿವಾಸನು ವಿಡಂಬನೆಯನ್ನು ಮಾಡಿ, ತಾನು ದುಃಖಿಸುತ್ತಿರುವಂತೆ ಒಂದು ವಿಡಂಬನೆಯನ್ನು ಮಾಡಿ, ತಾನೇ ಒಂದು ಕೊರವಂಜಿಯ ವೇಷವನ್ನು ಧರಿಸಿ ಬಕುಳ ಮಾಲಿಕೆಯ ಕಾರ್ಯವನ್ನು ಸುಲಭವಾಗಿಸಲಿಕ್ಕಾಗಿ ಆಕಾಶರಾಜನ ಅರಮನೆಗೆ ಹೋಗಿ ಧರಣಿದೇವಿಗೆ ತಾನು ಕುರಿ ಹೇಳಿರುತ್ತಾರೆ. ಪಾದಯಂತಿ ವಾಗವೈ ಅನಷ್ಟಸ್ಮಾತ್ ಪ್ರಾಣಾನಾಮಿತಿ ಪ್ರಾಣಾನಾಮ ವಾಗ ಉತ್ತಮೇತ್ಯತು ತಮಾ ಸಮಯಾವಿಷಿತ ಇತಿ ಸಮಯಾವಿಷಿತೆ ಸೂರ್ಯೇ ಷೋಡಶಿನಃ ಸ್ತೋತ್ರಂ ಉಪಾಕರೋತಿ ಇತ್ಯುಪಾಕರೋತಿ ಯತಸ್ಮಿನ್ನೇ ವೈ ಲೋಕೇಂದ್ರಾವೃತ್ರಮಾನ್ಯ ಸಾಕ್ಷಾತ್ ಸಾಕ್ಷಾತ್ ದೇವಾವಜ್ರಂ ಭ್ರಾತೃಯಾಯ ಪ್ರೇತಿ ಹರತಿ ಅರುಣಭಿಷಂಗೈ ಚರುಣಾಭಿಷಂಗಃ ಸ್ವಃ ದಕ್ಷಿಣಾಯ ಏತದೇ ವೈ ವಜ್ರಸ್ಯ ರೂಪಂ ಸಮರಜ್ಯಾಮರಜ್ಯೈ ಪ್ರಾಧರಣಂ ಜ್ಯೋತಿ ಅಗ್ನಿ ದೇವತಾನಾಂ ಜ್ಯೋತಿ ವಿರಾಟ ವಿರಾಟ ಛಂದಸಾಂ ಜ್ಯೋತಿ ವಿರಾಟ ವಿರಾಟ ವಜಾಗ್ನೌಸಮಿತಿ ತಿಷ್ಠತೆ ವಿರಾಜಮಿತಿ ವಿರಾಜಂ ಅಭೇ ಸಮಿತಿ ರಜ್ಯತೆ ತಸ್ಮಾತ್ ತದ್ ಜ್ಯೋತಿ ಉಚ್ಯತೆ ಸೋಮೋ ಪ್ರಾತಃ ಸವನಮಿತಿ ಪ್ರಾತಃ ಸವನಂ ವಹತಃ ಯಥಾ ಪ್ರಾಣೈತಿ ಪ್ರಾಣಃ ಪಾನೈತ್ಯ ಪಾನಃ ಚ ದೋ ಮಾಧ್ಯಂ ದಿನೌ ಸವನಂ ಯಥಾ ಚಕ್ಷು ಚ ಶ್ರೋತ್ರಂ ಚ ದೋ ತೃತೀಯ ಸವನಮಿತಿ ತೃತೀಯ ಸವನಂ ಯಥಾ ವಾಕ್ ಚ ಪ್ರತಿಷ್ಠೇತಿ ಪ್ರದೇಶ ಚ ಪುರುಷ ಸಂಹಿತೈತಿ ಪುರುಷ ಸಂಹಿತಃ ವೈ ಏಷಃ ಯಜ್ಞಃ ಸೂರ್ಯಂ ಕಾಮಂ ಕಾಮಯತೇ ತಂ ಯತೇನ ಅಭಿಧಿ ಅಶ್ನುತೇ ಸರ್ವಂ ಹಿ ಅಸೂರಿಣಾ ಅಭ್ಯಸುತೈತ್ಯಭಿ ಅಶ್ನುತೇ ಅಗ್ನಿಸ್ತೋಮೇನ ಚಗ್ನಿ ಸ್ತೋಮೇನ ವೈ ಪ್ರಜಾಪತಿರಿತಿ ಪ್ರಜಾಪತಿ ಪ್ರಜಾಯತಿ ಪ್ರಜಾಃ ಅಸುಜತಾ ಅಗ್ನಿಸ್ತೋಮೇನ ಚಗ್ನಿ ಸ್ತೋಮೇನ ಏವ ಪರಿತಿ ತಾಸಾಂ ಪರಿಗೃಹೀತಾನಾಮಿತಿ ಪರಿಗೃಹೀತಾನಾಂ ಅಸ್ವತರ ಅನುಹಾಯೇತನು ಆಯಾನೆ ವಿದ್ವಾನ್ ಅಗ್ನಿ ಸೋಮೇನ ಯಜತೆ ಪ್ರೇತಿ ಪ್ರಜಾ ಇತಿ ಪ್ರಜಾ ಜನಯತಿ ಪ್ರೀತಿ ಪ್ರಜಾತಾ ಇತಿ ಪ್ರಜಾತಃ ಗೃಹ್ಣಾತಿ ತಸ್ಮಾತ್ ಜ್ಯೇಷ್ಠ ಯಜ್ಞ ಇತಿ ಜ್ಯೇಷ್ಠ ಯಜ್ಞ ಇತಿ ಪ್ರಜಾಪತಿರಿತಿ ಪ್ರಜಾಪತಿ ಸಾಹಿ ಏತೇನ ಅಗ್ರೇ ಅಯಜತ ಪ್ರಜಾಪತಿರಿತಿ ಪ್ರಜಾಪತಿ ಅಕಾಮಯತ ಪ್ರೇತಿ ಜಾಯೇಯ ಇತಿ ಸಾಮುಖತಃ ದ್ರವೃತಮಿತಿ ತ್ರೇವೃತಮಿತಿ ಅಗ್ನಿ ದೇವತಾ ಗಾಯತ್ರೀ ಛಂದಃ ಸಾಮ ಬ್ರಾಹ್ಮಣಃ ಮನುಷ್ಯಾನಾಂ.
अजहूनाम तस्मादे मुख्याः मुखतः हि असृज्यन्ता उरसः अभ्यामिति बाहोभ्याम् पञ्चदशमिति पञ्चदशमुनिर्ति इन्द्रः देवता अन्विति असृज्यता दृष्टव छन्दः बृहत् सामाराजन्यः पशूनां तस्मात् ते वीर्यावन्त इति वीर्यावन्तः वीर्यात् हि असृज्यन्ता मध्यतः सप्तदशमिति सप्तादश निरति विश्वे देवाः देवताः अन्विति जगति छन्दः वैरूपं साम वैश्यः मनुष्याणां तस्मात् ते आद्याः अन्नधानादिच्छन्नधानात् हि असृज्यन्ता मध्यतात् तस्मात् अन्येभ्यः भूयिष्ठाः हि देवताः अन्विते असृज्यन्तः एकविकंसमित्येकविकंसं निरति अमिमीताम् अनुष्टविद्यन छन्दः अन्विते असृज्यता वैराजं सामशूद्रः मनुष्याणाम् अश्वः पशूनां तस्मात् तौ भूतसङ्ग्रामिणा विधिभूत अश्वः च शूद्रः च तस्मात् शूद्रः यज्ञे अनवक्लुब्धैत्यनवक्लुब्धः न हि देवतान्विति असृज्यत तस्मात् पादौ वेदि बद्धः हि असृज्येतां प्राणैः प्राणाः वै त्रिवर्तते त्रिवर्ते अर्धमासा इत्यर्थमासा प्रजापतिः इमे लोकाः असौ आदित्यः एकविंशैश्चैकविंशः एते श्रिताः एतस्मिन् प्रतिष्ठिता इति प्रतिष्ठिताः यः एवं वेदा एतस्मिन् एव श्रूयते एतस्मिन् तिष्ठति प्रातस्तमनैति प्रातस्तमने वै गायत्रेण त्रिवृत सोमाय ज्योतिः दधत् यदि त्रिवृतेति त्रिवृता ब्रह्मवर्चसेनेति ब्रह्म वर्चसेन पञ्चदशाय ज्योतिः दधत् यदि पञ्चदशेनेति पञ्चदशेन ओजसा वीद्येन सप्तदशायेति सप्तदशाय ज्योतिः दधत् यदि सप्तदशेनेति सप्तदशेन प्राजापत्येनेति प्राजापत्येन प्रचरणेनेति प्राचरणेन एकविकंसायेत्येकविकंसाय ज्योतिः दधत् यदि सोमाय ज्योतिः दधत् यदि असोहिति सोमे एव स्तोमम् अभिप्रेति यावन्तः वै स्तोमाः धावन्तः कामाः धावन्तः लोकाः धावन्ति ज्योतिकंसि एतावतः एव स्तोमान् एतावतः कामान् एतावता लोकान् एतावन्ति ज्योतिकंसि ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सा तु वै यजेतायः अग्निष्ठोमेनेत्यग्ने स्तोमेन यजमानः च सोमेन यजेता इति यस्य त्रिवृतमिति त्रिवृतमुदर्यन्तीत्यन्तहायन्ति प्राणानिति प्राणार्थस्यान्तहायन्ति प्राणेष्विति प्राणेषु मे असतो इति खलु वै यज्ञेन यजमानः यजते यस्य अन्तर्यन्तीत्यन्तहायन्ति वीर्यो दस्यान्तहायन्ति वीर्ये असतो इति खलु वै यज्ञेन यजमानः यजते यस्य सप्तदशमिति सप्तदशमन्तर्यन्तीत्यन्तहायन्ति प्रजामिति प्राजां दस्यान्तहायन्ति प्रजायामिति प्राजायां मे अपि असत् इति खलु वै यज्ञेन यजमानः यजते यस्य एकविकंसमित्येकविकंसाम् अन्तर्यन्तीत्यन्तहायन्ति प्रतिष्ठामिति प्रतिष्ठां दस्यान्तहायन्ति प्रतिष्ठायामिति प्रतिष्ठायां मे अपि असत् इति खलु वै यज्ञेन यजमानः यजते त्रिनवमिति त्रिनवम् अन्तर्यन्तीत्यन्तहायन्ति ऋतोनुज तस्य नक्षत्रियां च अन्तायन्ति ऋतुषु मे अपि असत्
सरस्वते नक्षत्रियायाञ्चाभिराजेति वीराजेति खलो वै यज्ञेन यजमानः यजते यस्यात्रयः त्रिकं समन्तर्यन्ति इत्यन्तायन्ति देवताः तस्यान्तायन्ति देवतासो मे अभिते असतोति खलो वै यज्ञेन यजमानः यजते यः वै स्वमानाम् अवमम् परमतामेव गच्छति त्रिवर्तते त्रयवर्त वै स्तोमानाम् अवमः त्रिवर्तते त्रयवर्त परमः याः एवं वेद परमतामेतम् रात्रम् अवसताम् तौ येति आहरताम् तेन अयजेताम् तदा वै तौ स्वर्गमिति सुभागम् लोकम् अयिताम् या एव लक्ष्मीम् क्षीरसमुद्रराजतनयाम् एन्नुत्त क्षीरसागर पुत्रिकेयादन्तः पद्मावतियन्नु स्तुतिसिकोंडु इदो इल्लि देवि श्री पद्मावतिय ಮಂಗಲ ಸೂತ್ರಕ್ಕೆ ಕ್ಷೀರಾಭಿಷೇಕವನ್ನು ಮಾಡಿದ್ದಾರೆ ಅರ್ಚಕರು. ಪದ್ಮಾವತಿ ಶ್ರೀನಿವಾಸರ ದಿವ್ಯ ಕಲ್ಯಾಣೋತ್ಸವದಂಗವಾಗಿ ಈ ಮಾಂಗಲ್ಯ ಪೂಜಾ ಕೈಂಕರ್ಯದಲ್ಲಿ ಮಾಂಗಲ್ಯ ದೇವತೆಗಳಾದ ಲಕ್ಷ್ಮೀನಾರಾಯಣರಿಗೆ ಇಲ್ಲಿ ವಿಶೇಷವಾದಂತಹ ಷೋಡಶೋಪಚಾರ ಪೂಜೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಲಾಗಿದೆ. ಪದ್ಮಾವತಿ ಶ್ರೀನಿವಾಸರ ವಿವಾಹದ ಸಿದ್ಧತೆಯಂಗವಾಗಿ ಭಗವಂತ ಶ್ರೀನಿವಾಸನು ತನ್ನ ಪತ್ನಿಯಾದಂತಹ ಲಕ್ಷ್ಮಿಯನ್ನು ಕೊಲ್ಹಾಪುರದಿಂದ ಕರೆಸಿಕೊಳ್ಳುತ್ತಾನೆ. ಶ್ರೀನಿವಾಸನನ್ನು ಆ ಮಹಾಲಕ್ಷ್ಮಿಯೇ ವಿವಾಹಕ್ಕೆ ಸಿದ್ಧಪಡಿಸುತ್ತಾಳೆಯಂತೆ. ಲಕ್ಷ್ಮಿ ಎದ್ದು ಶ್ರೀನಿವಾಸನಿಗೆ ತನ್ನ ಮನೋಭಿಪ್ರಾಯವನ್ನು ತಿಳಿದುಕೊಂಡವಳಾಗಿ ಸ್ವಾಮಿ, ನಾನೇ ನಿನಗೆ ತೈಲದಿಂದ ಅಭಿಷೇಕವನ್ನು ಮಾಡಬೇಕೆಂದು ನಿನ್ನ ಇಚ್ಛೆ ಇರುವುದಲ್ಲವೇ? ಇಗೋ ನಾನು ಸಿದ್ಧಳಾಗಿರುವೆನು ಎನ್ನುತ್ತಾ ಮಹಾಲಕ್ಷ್ಮಿಯೇ ಶ್ರೀನಿವಾಸನನ್ನು ಮದುಮಗನಾಗಿ ಸಿಂಗರಿಸುತ್ತಾಳೆಯಂತೆ. ಹೇಗೆ ಸಿಂಗಾರವನ್ನು ಮಾಡಿದ್ದಾಳೆ ಲಕ್ಷ್ಮಿ ಶ್ರೀನಿವಾಸನಿಗೆ ಎಂದರೆ, ಏಳು ಸ್ವಾಮಿ, ಈ ರತ್ನಮಯವಾದ ಆಸನದ ಮೇಲೆ ಕೂಡು ಎಂದು ಹೇಳಿದಳು ಮಹಾಲಕ್ಷ್ಮಿ. ಅದನ್ನು ಕೇಳಿದಂತಹ ಲೋಕನಾಯಕನಾದಂತಹ ಪರಮಾತ್ಮ ವಿಡಂಬನೆಯನ್ನು ತೋರಿಸುವ ಆ ಶ್ರೀನಿವಾಸ ಸಂತೋಷದಿಂದ ಎದ್ದು ಕಶ್ಯಪ, ಅತ್ರಿ, ಭರದ್ವಾಜ, ವಿಶ್ವಾಮಿತ್ರ ಮೊದಲಾದ ಋಷಿಗಳೆಲ್ಲರಿಗೆ ವಂದಿಸಿ ತನ್ನ ಪುರೋಹಿತರಿಗೆ ಹೇಳುತ್ತಾನೆ, ವಶಿಷ್ಠರೇ, ನನಗೆ ಮಜ್ಜನಕ್ಕೆ ಆಜ್ಞೆಯನ್ನು ಕೊಡಿರಿ ಎಂದು ಕೇಳಿಕೊಳ್ಳುತ್ತಾನೆ. ಅನಂತರ ಸರ್ವದೇವತೆಗಳನ್ನು ಕೇಳಿ ತನ್ನ ಕೇಶಗಳನ್ನು ಬಿಚ್ಚಿಕೊಂಡು ಪೂರ್ವಾಭಿಮುಖವಾಗಿ ಉತ್ತಮವಾದ ಆಸನದ ಮೇಲೆ ಕುಳಿತುಕೊಳ್ಳುತ್ತಾನೆ ಶ್ರೀನಿವಾಸ. ಆಗ ಸರ್ವದೇವತಾ ಸ್ತ್ರೀಯರ ಮಧ್ಯದಲ್ಲಿ ಒಪ್ಪುತ್ತಿರುವ ಸಮುದ್ರರಾಜನ ಪುತ್ರಿಯಾದ ಲಕ್ಷ್ಮೀದೇವಿ ತನ್ನ ಕೈಯೊಳಗೆ ತೈಲದಿಂದ ಯುಕ್ತವಾದ ಸುವರ್ಣ ಪಾತ್ರೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಪತಿಗೆ ತೈಲಾಭ್ಯಂಗವನ್ನು ಮಾಡುತ್ತಾಳೆ. ಲಕ್ಷ್ಮೀ ಕಲ್ಯಾಣಮು ಲೀಲತೋ ಪಾಡೆದ ಮಿದನೇಮು ಲಕ್ಷ್ಮೀ ಕಲ್ಯಾಣಮು ಲೀಲತೋ ಪಾಡೆದ ಮಿದನೇಮು ಲಕ್ಷ್ಮೀನಾರಾಯಣುಲೇ ಲಲನಯು ನೀಮುನು ಲಕ್ಷ್ಮೀ ಕಲ್ಯಾಣಮು ಲೀಲತೋ ಪಾಡೆದ ಮಿದನೇಮು
Thank you.
चरत्सईमाम पश्यत्तां वराहो भूत्वा हरत्तां विश्वकर्मा भूत्वा व्यमात्सा प्रथता सा पृथिव्यभवत् तत्पृथिव्यै पृथिवीत्वन्दस्यामश्राम्यत् प्रजापतिस्स देवान् सृजतवसून् रुद्राणादित्यान् ते देवा प्रजापतिमब्रवन् प्रजायामः इति सोऽब्रवीद्यथाहं युष्माकस्तपसा सृक्षेवन्तपसि प्रजननमिच्छध्वमिति तेभ्यो मायतनम् प्रायच्छदेते नायतनेन श्राम्यतेति ते अग्निनायतनेनाश्राम्यन्ते संवत्सर एका गामसजं ददां वसुभ्यो रुद्रेभ्य आदित्येभ्य प्रायच्छन्नेतागुं रक्षध्वमिति तां वसवो रुद्र आदित्या अरक्षन्दसा वसुभ्यो रुद्रेभ्य आदित्येभ्य प्राजायत त्रीणि च शतानि त्रयस्त्रिकं शतञ्चाधसैव सहस्रदम्यभवत्ते देवा प्रजापतिमब्रवान् सहस्रेण नो याजये दिशोऽग्निष्टोमेन वसून याजयत्त इमं लोकमजयन्तच्चादुःसमुक्षेन रुद्राण याजयत्तेन्दरिक्षमजयन्तच्चादुःसोऽतिरात्रेणादित्यान याजय ते मुन्लोकमजयन्तच्चादुःस्तदन्तरिक्षं व्यवैर्य तदस्माद्रुद्राघातुकानायतनाहितस्मादाहो शिथिलं वै मध्यममहस्त्रिरात्रस्य विहितदवैर्यते तित्रैष्टुभं मध्यमस्यान्न आज्यं भवति संज्ञानानि सूक्तानि सकंसति षोडशिनकंसकं सत्यन्नो धृत्या शिथिलं भावाय तस्मात्त्रिरात्रस्याग्निष्टोम एव प्रथममः स्यादसोक्ष्योऽथातिरात्र एष लोकानां निधृत्यै त्रीणि त्रीणि शतान्यनोचीनाहमव्यवच्छिन्नानि ददाति येषां लोकानामनुसन्दत्यैतस तन्न विच्छिन्द्याद्विराजन्ने द्विच्छिन्नदानीत्यथया सहस्रदम्यासीत् तस्यामिन्द्रश्च विष्णुश्च व्यायच्छेदाकुंसैवा इदं विष्णुः सहस्रं वक्ष्यतैति तस्यामकल्पे तान् विभाग इन्द्रस्तृतीये विष्णुस्तद्वा येषाभ्यनोच्यत उभाजिज्ञधुरिति तां वा येतामच्छावाक एव सकं सत्यथया सहस्रतमी साहोत्रे देयेति होतारं वा अभ्यतिरिच्यते यदतिरिच्यते होतानाप्तस्यापयिताथाहुरुन्नेत्रे देयेत्यतिरिक्ता वा एषा सहस्रस्यातिरिक्त उन्नेतर्त्विजा अथाहुः सर्वेभ्यः सदस्येभ्यो देयेत्यथाहुरुदाकृत्या सा वसञ्चरेदित्यथाहुः ब्रह्मणे चाग्निधे च देयेति द्विभागं ब्रह्मणे तृतीयमग्निध ऐन्द्रो वै ब्रह्मा वैष्णवोऽग्नीत् यथैव तावकल्पेतामित्यथाहुर्या कल्याणी बहुरूपा सा देयेत्यथाहुर्याद्विरूपो भयते येणी सा देयेति सहस्रस्य परिगृहीत्येतद्वा एतत्सहस्रस्यायिनकं सहस्रज्ञस्तोत्रियाः सहस्रं दक्षिणा सहस्रसंमितस्तु वर्गो लोकस्तु वर्गस्य लोकस्याभिजित्यै सोमो वै सहस्रममिन्दत्तमिन्द्रोऽन्वविन्दत्तौ यमोऽन्यागच्छत्तावब्रवीदस्तुमेत्राभीत्यस्तु हि इत्यब्रूतागं स यमेकस्यां वीर्यं पर्यवश्यधियं वा अस्य सहस्रस्य वीर्यं बिभर्तीति तावब्रवीदियं ममास्तेतद्युवयोरिति तावब्रूतागं सर्वे वा एतदेतस्यां वीर्यं परिपश्यामोकं समाहरामः इति तस्यामकं समाहरन् ददामप्सु प्रावेशयन् सोमायो देहेति सारोहिणी पिङ्गलैकायनी रूपं कृत्वा त्रयस्त्रिकं सदा च त्रिभिश्च सदैः सहोदैतस्माद्रोहिण्या पिङ्गलैकायन्या सोमं क्रीणीयात् य एवं विद्वान् रोहिण्या पिङ्गलैकायन्या सोमं क्रीणाति त्रयस्त्रिकं सदा चैवास्य त्रिभिश्च सतैः सोमक्रीतो भवति सुक्रीतेनेजते दामुप्सु प्रावेशयन्निन्द्रायो देहि दिशारोहिणी लक्ष्मणापष्टौ हि वार्त्रघ्नीरूपं कृत्वा त्रयस्त्रिकं सदा च त्रिभिश्च सतैः सहोदयित्तस्मात् रोहिणीं लक्ष्मणां वष्टौ हीं वार्त्रघ्नीं दद्याद्य एवं विद्वान् रोहिणीं लक्ष्मणां वष्टौ हीं वार्त्रघ्नीं ददाति त्रयस्त्रिकं सच्चैवास्य त्रीणि च सदानि सा दत्ता भवति तामप्सु प्रावेशयन् यमायो देहीति सा चरति मूर्खा तज्जघन्या रूपं कृत्वा त्रयस्त्रिकं सदा च त्रिभिश्च सदैः सहोदयित्तस्मात् चरति मूर्खान् तज्जघन्याम् अनुस्तरणीं कुर्वीत एवं विद्वान् चरति मूर्खान् तज्जघन्यामनुस्तरणीं कुरुते त्रयस्त्रिकं सच्चैवास्य त्रीणि च सदानि सामुष्मिन्लोके भवति
वागेव सहस्रतमीतस्माद्वरोदेयस्साहिवर सहस्रमस्य सा दत्ता भवति तस्माद्वरो न प्रतिगृह्यस्साहिवर सहस्रमस्य प्रतिगृहीतं भवति यं वर इति ब्रूयात् अथान्यां ब्रूयादियं ममेति तथा आस्य तत्सहस्रम प्रतिगृहीतं भवति उभयदयेनी स्यात् तदाहुरन्यदयेनी स्यात् सहस्रं वरस्तादेतमिति यैव वरकल्याणी रूपसमर्था सा स्यात् सा हि वरसमर्थे तामुत्तरेणाग्निध्रम्भर्याणि या हवनी यस्यान्ते द्रोणकलसमवघ्रापयेदाचिग्रकलसमक्यरुधारापये स्वच्छा त्वाभिसन्तिन्दवस्तमुत्रमिवसन्दवस्तामासहस्रावच प्रजयापसभिः सह पुनर्मावितदात्रेर्दे प्रजयैवैनं मधुभिरय्या सम्पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेवी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు పిడికిట తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు పిడికిట తలంబ్రాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు Yeah.
ಹಾ